ओम मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र द्विरुक्तप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र तृतीयः पाठः गतपाठः प्रवृत्तः। अस्मिन् तृतीये पाठे आदौ तावत् वयम् एकं बहुव्रीहिवत् इति सूत्रस्थं विचारं कृतवन्तः। यद्यपि विगतपाठे एव इदं सूत्रम् अस्माभिः आरब्धं, परन्तु गतपाठे तत्र विशेषेण एकैकया आहुत्या इति प्रयोगे कश्चन विचारः कृतः। नाम तत्र बहुव्रीहि समासः, बहुव्रीहि समासवद्भावः अथवा बहुव्रीहिवद्भावः तत्र भवति इति कृत्वा तत्र स्त्रियाः पुंवद्भाषितपुंसकादनौ इत्यादिना सूत्रेण पुंवद्भावः भवति। पूर्वपदम् एका इति रूपेण यत् श्रूयते तत् एक इति रूपेण तत्र श्रूयते। तत्रापि स्फुटं प्रयोजनं तु पुंवद्भावस्य अवग्रहे भवति इति तत्र उक्तम्। इह पूर्वभागे पुंवद्भावात् पूर्वभागे पुंवद्भावात् अवग्रहे विशेषः, नाम अवग्रहे अत्र कश्चन विशेषो भवति इति। ततः तत्र न बहुव्रीहौ इत्यत्र पुनः बहुव्रीहिग्रहणं मुख्यबहुव्रीहिलाभार्थम्। नाम यत्र प्राधान्येन बहुव्रीहिः विधीयते, नाम अतिदेशविषयः यत्र न गम्यते तत्र अपि तत्र वस्तुतः नाम न बहुव्रीहौ इति निषेधः न प्रवर्तते। तदर्थम् अत्र न बहुव्रीहौ इत्यत्र बहुव्रीहौ इति ग्रहणं कृतं भवति। एवं खलु। अतः न बहुव्रीहौ इति बहुव्रीहेः निषेधः तु अत्र न प्रवर्तते एव। ततः अग्रे तत्र उक्तं तेन अतिदिष्टबहुव्रीहौ सर्वनामता अस्त्येवेति प्राञ्चः। नाम अतिदिष्टे बहुव्रीहौ अत्र सर्वनामत्वं भवत्येव, सर्वनामत्वस्य अपायः न भवति इति प्राचीनाः कथयन्ति। नव्यानां दृष्टिः तु तत्र उपस्थापिता। वस्तुतस्तु भाष्यमते प्रत्याख्यातमेतद्, नाम न बहुव्रीहौ इति भाष्यमते तु प्रत्याख्यातं वर्तते, नाम सूत्रस्य अनपेक्षा उक्ता वर्तते। ततश्च सूत्रमते अपि बहुव्रीह्यर्थे अलौकिके विग्रहे निषेधकं। नाम सूत्रं यदि सूत्रमपि पुरस्कृत्य अत्र यदि वयं प्रवर्तामहे तर्हि अलौकिकविग्रहे एव अत्र निषेधः वक्तव्यः भवति बहुव्रीहिसंज्ञायाः, न तु बहुव्रीहौ। नाम सम्पन्ने बहुव्रीहौ तु तत्र बहुव्रीहिसंज्ञायाः निषेधः न प्रवर्तते इति अस्माभिः शब्दाधिकारे पठितं। कथयति इति इह अतिदेशशङ्कैव निरस्ता इति। नाम तस्मात् अत्र बहुव्रीह्यतिदेशप्रयुक्तसर्वनामकार्याभावशङ्का एव नास्ति इति तत्र शङ्का एव न सम्भवति। तर्हि तत्र बहुव्रीहेः निषेधस्य प्रवृत्तिः अपि कुतः? समीचीनं। यतः अलौकिकविग्रहवाक्ये एव तत्र निषेधः उक्तः वर्तते। सम्पन्नस्य बहुव्रीहेः निषेधस्तु न उच्यते। तस्मात् एकैकस्मै इत्यादिषु सर्वनामकार्याणि स्मै इत्यादीनि सम्भवन्ति इति तत्र अस्माभिः पठितं। तदनन्तरम् आबाधे च इति सूत्रम् अग्रिमम् अस्माभिः पठितं। तस्य अर्थः दृष्टः। पीडायां द्योत्यायां द्वे स्तः बहुव्रीहिवच्च इति।
गतगतः इति उदाहरणं पठितं। विरहात् पीड्यमानस्य एषा उक्तिः भवति इति तत्र पठितं। पुनः बहुव्रीः वद्भावात् सुब्लुकपि अत्र भवति। गतगता इति अग्रिमम् उदाहरणं दृष्टम्। अत्र पुंवदभावः भवति। समीचीनम्। आबाधे च इति सूत्रानन्तरम् अग्रे ये विधयः द्वित्वविधयः पठिष्यन्ते तत्र कर्मधारयवद्भावः अपेक्षितः। तत्र कर्मधारयवद्भावः अपेक्षितः इति कृत्वा तत्र आदौ तु अधिकारः कृतः कर्मधारयवदुत्तरेषु इति। तत्रोक्तं यत् इह उत्तरेषु दुर्वचनेषु कर्मधारयवत् कार्यं कर्मधारयवत् कार्यं भवति अथवा कर्मधारयवद्भावः भवति। ये इतः अग्रे द्वित्वविधयः वक्ष्यन्ते तत्र एवं ततः एतावानेव भागः अस्माभिः गतपाठे पठितः। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्। तत्र उक्तम् एकस्याः एव गमनकर्त्र्याः द्विः कथनात् सामानाधिकरणं स्त्रीलिङ्गम् उत्तरपदम् इति स्त्रियाः पुंवतिति पुंवत्वं बहुव्रीहिवत्वात् उत्तरपदत्वस्यापि सत्वात् तदाह इह पुंवदभाव इति कर्मधारयवदुत्तरेषु कार्यं स्यात् इति शेषः। एवं खलु इमाः पङ्क्तयः गतपाठस्य अन्ते आसन्। तत्र आबाधे च इत्यनेन सूत्रेण सम्बद्धाः अपि काश्चन पङ्क्तयः आसीत्। किञ्च कर्मधारयवदुत्तरेषु इति सूत्रसम्बद्धा अपि पङ्क्तिः अन्ते अस्माभिः पठिता गतपाठस्य अन्ते। अधुना तावत् अग्रिमः पाठः आरब्धव्यः वर्तते। गतपाठे तावत् एतावानेव विशेषः अस्माभिः तत्र पठितः। अयञ्च तृतीयः पाठः अस्य द्विरुक्तप्रकरणस्य अस्माकं क्रमे सम्पन्नः। अधुना तावत् द्विरुक्तप्रकरणस्यास्य अस्माकं क्रमे तत्र चतुर्थः पाठः आरब्धो भवति। समीचीनं। तत्र चतुर्थे अस्मिन् पाठे अग्रे अस्माभिः वार्तिकम् एकं पठनीयं वर्तते। तत्र व्याख्याता कथयति कर्मधारयवत्वस्य फलमाह इति कथयति। नाम इतः अग्रे ये विधयः पठिष्यन्ते तेषु कर्मधारयवद्भावस्य प्रयोजनं किं फलं किम् इति चेत् तस्य प्रयोजनम् एकेन वार्तिकेन उच्यमानं वर्तते। फलमाह प्रयोजनमिति मूले पश्यन्तु। प्रयोजनं सुब्लोपपुंवद्भावान्तोदात्तत्वानि इति। प्रयोजनमिति प्रथमान्तं पदं भवति वार्तिके। पुंवद्भावान्तोदात्तत्वानि इति प्रथमाविभक्तेः बहुवचनान्तं पदं भवति। सुपां लोपः सुब्लोपः, सुब्लोपश्च पुंवद्भावश्च अन्तोदात्तत्वञ्च सुब्लोपपुंवद्भावान्तोदात्तत्वानि एवं रीत्या इतरेतरयोगद्वन्द्वेन प्रकृतिविग्रहः कर्तव्यः। एवं खलु। तर्हि पश्यन्तु, सुब्लोपः पुंवद्भावः अन्तोदात्तत्वञ्च इति त्रीणि प्रयोजनानि तत्र कर्मधारयवद्भावं कृत्वा अस्माकं सिद्धानि भविष्यन्ति इतः उत्तरेषु विधिषु इति वार्तिकस्य अर्थः। व्याख्याता कथयति सुब्लोपादीनां प्रत्येकान्वय अभिप्रायम् एकवचनम्। एवं खलु। नाम तत्र
प्रयोजनम् इत्यत्र एकवचनं दृश्यते खलु। किम् एकमेव प्रयोजनं वा? न, प्रयोजनानि तु त्रीणि वर्तन्ते, त्रिचतुराणि प्रयोजनानि वर्तन्ते। तत्र प्रत्येकम् अभिप्रायकम् एकवचनं, नाम अत्र प्रयोजनम् इति एकवचनं यद् वाक्ये प्रयुक्तं वर्तते तत् सर्वम् अपि अभिप्रायं, नाम एकम् एकम् अर्थात् प्रत्येकम् अपि अभिप्रायं पुरस्कृत्य तत्र एकत्वम् उक्तं वर्तते, यस्य प्रत्येकप्रयोजनेन सह अन्वयः वर्तते। अतएव उक्तं प्रत्येकान्वयाभिप्रायमेकवचनं। तच्च अस्माभिः एतादृश एकवचनस्य, नाम प्रत्येकान्वयाभिप्रायम् एकवचनं यद् भवति तादृश एकवचनम् अस्माभिः प्राक्तनेषु तत्र प्रकरणेषु तत्र तत्र श्रुतं वर्तते। एवं खलु। अस्तु, अग्रे किमुच्यते? अन्तोदात्तत्वानि मूले उक्तं खलु, नाम तत्र अन्तोदात्तत्वम् इत्यपि एकं प्रयोजनं भवति। तस्य व्याख्यानं करोति। अनुदात्तञ्च इति अधिकृतमपि भाष्यप्रामाण्यात् नात्र सम्बध्यते इति भावः। नाम तत्र यदि वयम् इदं सूत्रं यदि पश्यामः, किम् अनुदात्तञ्च इति, तर्हि अत्र विषयः स्पष्टतां गच्छति। तत्र उक्तं द्विरुक्तस्य परं रूपम् अनुदात्तं स्यात् इति। अनुदात्तञ्च इत्यस्य सूत्रस्य अर्थो भवति अष्टमाध्यायस्य प्रथमपादस्य तृतीयम् इदं सूत्रं भवति। सम्यक्। तर्हि तदेव कथयन् नाम एतद् वार्तिकवचनसामर्थ्यात् तत्र अन्तोदात्तत्वम् इत्युक्तम्। अनुदात्तञ्च इत्यनेन तु किं क्रियते? द्विरुक्तस्य परं रूपम् अनुदात्तं स्यात् इत्युच्यते। तन्नात्र अपेक्षितं। तदेव कथयति अनुदात्तं च इति अधिकृतमपि भाष्यप्रामाण्यात्, नाम तस्य अत्र अधिकारः वर्तते। तस्य अधिकारे एव कर्मधारविदुत्तरेषु इत्यादयः वर्तन्ते। तस्य अधिकारः अत्र अस्ति चेदपि तस्य अत्र सम्बन्धः नास्ति कर्मधारयोद्भावक्षेत्रे। कुतः? भाष्यप्रामाण्यात्। भाष्ये अतएव एतत् सङ्कलनं कृतं वर्तते। किं प्रयोजनं पुंवद्भावान्तोदात्तत्वानि इति। एवं खलु। अतः अनुदात्तञ्च इति एतेन विहितं कार्यमत्र न प्रवर्तते, परन्तु अन्तोदात्तत्वमेव अत्र भवति। अनुदात्तञ्च इत्यस्य सम्बन्धः अत्र नास्ति, तदत्र न सम्बध्यते इति भावः। सम्यक्। इति एतावान् अर्थगतः विशेषः अथवा प्रयोजनगतः विशेषः अत्र उक्तः। वार्तिकस्य अर्थस्तु ज्ञातः एव, परन्तु अर्थं विज्ञाय वार्तिकस्य प्रयोजनम् अपि अस्माभिः तत्र स्पष्टीकृतम्। एवं खलु। अतः एवं वार्तिकम् उपस्थाप्य ततः परम् अग्रे अत्र सूत्रम् उच्यते। सूत्रं वर्तते एवं। प्रकारे गुणवचनस्य इति। तत्र प्रकारे इति यत्पदं वर्तते तत्पदं भवति सप्तम्यन्तं, सप्तमी विभक्तेः एकवचनान्तं भवति। गुणवचनस्य इति तु षष्ठ्यन्तं पदं भवति, षष्ठीविभक्तेः एकवचनान्तं भवति। गुणनिमित्तकः वचनः गुणवचनः इति उत्तरवदलोऽपि समासोऽपि कर्तुं शक्यते। गुणस्य वचनः गुणवचनः इत्यपि वक्तुं शक्यते। अत्रापि सप्तमी विभक्तिः नैव षष्ठी विभक्तिः भवति। अत्र तु प्रकारे इत्यत्र सप्तमी भवति। ततः प्रकृते सर्वस्य द्वे इति अधिकारः लभ्यते।
कर्मधारयवदुत्तरेषु इत्यस्माच्च सूत्रात् कर्मधारयवत् इति च अत्र लभ्यते। एवं किल। व्याख्याता अग्रे कथयति प्रकारशब्दः सादृश्ये वर्तते व्याख्यानात् इति अभिप्रेत्य आह। नाम प्रकारशब्दः सादृश्यार्थे प्रकृते विवक्षितः वर्तते। कुतः? व्याख्यानबलात् इति अभिप्रायं पुरस्कृत्य कथयति। किं कथयति? सादृश्ये द्योत्ये इति मूले सूत्रार्थः अवलोक्यताम्। सादृश्ये द्योत्ये गुणवचनस्य द्वे स्तः तच्च कर्मधारयवत् इति उक्तम्। एवं खलु। नाम सादृश्यं यत्र द्योत्यमानं भवति तदा गुणवचनः यः शब्दः वर्तते अथवा गुणवाचकः यः शब्दः वर्तते तस्य द्वे भवतः नाम द्वित्वं भवति। अपि च कर्मधारयवत् तस्य कर्मधारयवद्भावोऽपि भवति इति भावः। एवं किल। ततः अग्रे कथयति गुणवचनशब्देन आकडारात् इति सूत्रभाष्य परिगणिताः शब्दाः गृह्यन्ते इति ओतो गुणवचनात् इत्यादौ प्रपञ्चितमिदं। भवन्तः स्मरेयुः अस्माभिः ओतो गुणवचनात् इति सूत्रं पठितमासीत्। तत्र अनेन एव व्याख्यात्र स्पष्टीकरणं कृतं। कथं कृतमिति चेत् तत्र गत्वा एकवारं पश्यामः। तत्र उक्तं नाम भाष्यस्य एव पङ्क्तयः तत्र उक्ताः वर्तन्ते। यदि भवन्तः ओतो गुणवचनात् इत्यत्रत्यं बालमनोरमाव्याख्यानम् उद्घाट्य पश्यन्ति तर्हि स्पष्टीभविष्यति, विषयोऽपि स्मृतः भविष्यति। तत्र अस्माभिः पठितं वर्तते। तत्र उक्तं समासकृदन्ततद्धितान्त अव्ययसर्वनामजातिसङ्ख्या संज्ञाशब्दव्यतिरिक्तम् अर्थवच्छब्दरूपं गुणवचनसंज्ञं भवति इति उक्तं। क्व उक्तम्? आकडारादेका संज्ञा भाष्ये। अतः तद् प्रकृते गुणशब्दत्वेन ग्राह्यं। तदेव व्याख्याता अत्र स्मारयन् अस्ति यत् गुणवचनशब्देन आकडारात् इति सूत्रभाष्ये परिगणिताः नाम तत्र भाष्ये ये परिगणिताः शब्दाः गृह्यन्ते इति तदेव ओतो गुणवचनात् इत्यत्र प्रपञ्चितं। नाम ओतो गुणवचनात् इति सूत्रपठनवेलायाम् अस्माभिः इदं प्रपञ्चितमिदम् इति कथयति। अतः सः गुणवचनः शब्दः अपि अत्र अस्माभिः बुद्धौ स्थापनीयः। ते एव गुणवचनाः अत्र विवक्षिताः वर्तन्ते इति कृत्वा तद् गुणवचनत्वस्य लक्षणं मनसि कृत्य अस्माभिः अत्र उदाहरणेषु प्रवर्तनीयं भवति। समीचीनम्। अग्रे कथयति तेनेति इति कथयति कर्मधारयवत्वेन इत्यर्थः। ततः पूर्वं किमुक्तमस्ति? सूत्रार्थः एकः उक्तः अस्ति। एवं खलु। सादृशे द्योत्ये गुणवचनस्य द्वे स्तः तच्च कर्मधारयवत्। कथयति कर्मधारयवदुत्तरेषु इति अधिकाराः नाम कर्मधारयवत् भवन्ति इति कुतः उच्यते? यतोहि कर्मधारयवदुत्तरेषु इति अधिकारः कृतः वर्तते। तत्र उत्तरेषु कर्मधारयवत् नाम उत्तरेषु इदमपि एकम् अन्यत् वर्तते खलु, वा न वा? उत्तरेषु इदमपि एकं वर्तते। अतः तत्र नाम अत्र कर्मधारयवद्भावः अपि अवगन्तव्यः। तेनेति तेन पूर्वभागस्य पुंवद्भावः तस्य फलं कथयति व्याख्याता इङ्गितं करोति। तत्र तेनेति कर्मधारयवत्वेन इत्यर्थः। नाम कर्मधारयवद्भावः कृतः यदि तर्हि प्रयोगः अस्ति अस्माकं सविधे अग्रे पट्वी पट्वी इति साधनीयं वर्तते।
वस्तुतः पटुपट्वी इति साधनीयं वर्तते, परन्तु तत्र पट्वी पट्वी एवं रीत्या द्वित्वयुक्ता स्थितिः भवति। नाम तत्र स्त्री नाम पटुः स्त्री काचित् या भवति, तत्सदृशी काचित् स्त्री या अन्या भवति, सा पटुपट्वी इत्युच्यते। तत्रोक्तं नाम कर्मधारयवत्वेन इत्यर्थः इत्युक्तं केन तेनेति। तदनन्तरं कथयति पुंवद्भाव इति। पुंवद् कर्मधारय इत्यनेन इति शेषः। पुंवद्कर्मधारय जातीयदेशीयेषु इति अस्माभिः समासेषु पठितं, भवन्तः स्मरेयुः। अतः प्रकृते पुंवद्भावः अपि भवति। प्रथमः पट्वी इति शब्दः यः वर्तते सः पुंवद्भावं प्राप्नोति। अतः तत्र स्त्रीप्रत्ययस्य निवृत्तिः भवति, ङी इत्यस्य निवृत्तिः भवति, पटु इत्येव अवशिष्यते। अतः पटुपट्वी इति रूपं तत्र सिद्धं भवति। अग्रे कथयति पट्वी शब्दस्य द्विर्वचने कथमस्य रूपसिद्धिः जाता वर्तते तत् स्पष्टीकुर्वन्नस्ति। पट्वी शब्दस्य द्विर्वचने कर्मधारयवत्वात्, नाम कर्मधारयवद्भावः अत्र क्रियते इति कारणात् पुंवद्कर्मधारय जातीयदेशीयेषु इति पूर्वखण्डस्य पुंवत्वे पट्वी इति यः शब्दः वर्तते सः अत्र खण्डशब्दत्वेन उच्यमानः अस्ति व्याख्यात्र। पूर्वखण्डस्य पुंवत्वे रूपमिति भावः, नाम पुंवत्वे सति इदं रूपं भवति इति भावः। सम्यक् कथयति यद्यपि बहुव्रीहिवत्वे अपि स्त्रियाः पुंवत् इति पुंवत्वात् इदं सिद्धम्। एवं खलु मानव बहुव्रीहिवद्भावं कुर्मः यदि, तर्हि अपि स्त्रियः पुंवद्भाषितपुंसकादनौ समानाधिकरणे स्त्रियामपूर्णे प्रियादिषु इत्यनेन सूत्रेण एव तदेव पुंवद्भावः सिद्धः भवति खलु। तथापि कथयति कारिका इत्यादि कोपधादिष्वपि पुंवत्वार्थं कर्मधारयवत् इति वचनम् इति भावः। एवं खलु कारिका इत्यादि कोपधादिष्वपि, एवं खलु कारिका इति वक्तव्यं स्यात्। तत्र कथयति इति कोपधादिष्वपि, नाम कोपधादिष्वपि पुंवत्वार्थं, नाम पुंवद्भावः यथा स्यात् तदर्थं कर्मधारयवद्भावः, तदर्थमत्र कर्मधारयवद्भावः इति उच्यते। एवं किल कारिका इति वस्तुतः द्वित्वयुक्तरूपम् इति न, यतोहि कारिका इत्यादि कोपधादिषु इति उक्तम् अस्ति। एवं किल पुंवत्वार्थं कर्मधारयवत् इति वचनमिति भावः। तर्हि प्रकृते कर्मधारयः यदि वर्तते तर्हि कारिका इत्यत्र पुंवद्भावत्वेन किं सिद्ध्यति वानपः। अत्र विवक्षा का अस्ति इति अवगन्तव्यमस्ति। अत्र तदेव वस्तुतः तथैव अस्याः पङ्क्तेः समन्वयनं कर्तव्यं। कारिका इति शब्दः वर्तते खलु, तस्य पुंवद्भावस्य निषेधः उच्यते खलु, न कोपधायाः। एवं किल तर्हि प्रकृतेपि यदि कारिका इत्यस्य प्रकारे गुणवचनस्य इत्यनेन द्वित्वं यदि क्रियेत तर्हि कारिका इत्यवस्थायां कारिका इति यद् वर्तते तस्य पुंवद्भावः न स्यात्। कुतः न कोपधायाः,
वा न वा? अतः तत्र कारिका इत्येव स्यात्। कारककारिका इति यथा पटुपट्वी इति वत् कारककारिका इति यदि रूपं विवक्षितं स्यात् तदा तत्र पुंवद्भावः न स्यात्। एवं खलु? अतः तत्र कुतः न स्यात्? नकोपधायाः इति निषेधः उक्तः वर्तते। अतः नकोपधायाः इत्यस्य इति निषेधमपि प्रबाध्य प्रकृते पुंवद्भावः भवेदेव इति एतदर्थं तत्र कर्मधारयवत् इति वचनं क्रियते, नाम तस्य चारितार्थ्यं वर्तते। अतः विचिन्त्य एव अयम् अपि अतिदेशः तत्र आरब्धो वर्तते इति अत्र अस्माभिः बुद्धौ स्थापनीयम्। सम्यक्। ततः एतावता तत्र उदाहरणं पटुपट्वी इति एकम् उदाहरणम् अस्माभिः दृष्टं। ततः पूर्वं पटुपट्वी इत्यतः पूर्वं मूले एका पङ्क्तिः अपि उक्ता वर्तते खलु, समासस्य इति अन्तोदात्तत्वञ्च इत्यपि उक्तं खलु। नाम अन्तोदात्तत्वं भवति इत्यपि प्रयोजनं भवत्येव। मूले उक्तम् अस्ति तत्। सूत्रमेव वर्तते किं, समासस्य तेन अन्तोदात्तत्वञ्च भवति। यदा कर्मधारवद्भावः अत्र क्रियते तदा अन्तोदात्तत्वमपि अत्र अस्माकं सविधे उपलब्धं भवति इति भावः। एवं किल? तत्र अन्तः उदात्तः स्यात्, समासस्य अन्तः उदात्तः स्यात् इत्येव अर्थः उच्यते अस्य। कस्य? समासस्य इति। अतः पटुपट्वी पटुपटुः। पटुपट्वी इति तु पुंवद्भावपक्षे रूपं साधितम्। इदानीम् अपरमपि रूपं साध्यते। किं? पटुपटु इति उच्यते। पटुपटुः स्त्रीलिङ्गे एव इदमपि कथयति। ओतो गुणवचनात् इति ङीषभावे पुंसि च द्विर्वचने रूपम् इति। यस्मिन् पक्षे ङीष् न भवति तस्मिन् पक्षे प्रकृते पुंसि च नाम पुंवद्भावः उच्यते। केन? तदेव पुंवद् तत्र कर्मधारये वदुत्तरेषु, नाम यथा कर्मधारये समासे वर्तते व्यवस्था तद्वत् अत्रापि इति भावः। एवं खलु? ततः कथयति पटुसदृशः इति मूले उक्तं खलु। पटुसदृशः ईषत्पटुरिति यावत् इति। पटुसदृशः इति नाम इत्यर्थः इति शेषः फलितमाह। ईषत्पटुरिति इह अग्रे उक्तम्। इह गुणवचनशब्दस्य गुणोपसर्जनद्रव्यवाचित्वम् एव इति भ्रमं निरस्यति। पुनः पश्यामः पङ्क्तिं। नाम ईषत्पटुरिति इति अर्थः उक्तः खलु। तदनन्तरं किं कथयन् अस्ति पश्यामः। वदति इह गुणवचनशब्दस्य गुणोपसर्जनद्रव्यवाचित्वम् एव इति भ्रमत्वं निरस्यति। अर्थात् प्रकृते गुणशब्दः यः उक्तः वर्तते, नाम ओतो गुणवचनात्, तर्हि गुणवचनशब्देन तत्र तदेव गुणोपसर्जनद्रव्यवाचित्वम् एव अस्य वर्तते गुणवचनशब्दस्य। एतादृशं नास्ति इति भ्रमः यः जायते दृष्ट्वा अथवा जिज्ञासा वा जायते अध्येतुः तर्हि तत्र तादृशजिज्ञासायां कथयति गुणोपसर्जने इति मूले पश्यन्तु। गुणोपसर्जनद्रव्यवाचिनः केवलगुणवाचिनश्च इह गृह्यन्ते इति इत्यस्ति। अर्थात् तदेव गुणवचन इति शब्दः यः प्रयुक्तः वर्तते तेन गुणसहित गुणविशिष्टः गुणी, अर्थात् गुणविशिष्टः गुणी यः वर्तते तद्वाचकः यः शब्दः वर्तते, अर्थात् गुणविशिष्टः गुणसहितः गुणवाचकः यः शब्दः वर्तते
अपि च केवलः गुणवाचकः च यः शब्दः वर्तते तस्य ग्रहणम् अत्र क्रियते। यथा तत्र अग्रे उदाह्रियते शुक्लशुक्लं रूपं शुक्लशुक्लः पटः इत्यस्ति। शुक्लः पटः एवं रीत्या कथयामः चेत् श्वेतः इति गुणः अथवा शुक्लत्वम् इति गुणः यस्मिन् वस्त्रे वर्तते तस्य वस्त्रस्यापि ग्रहणं भवति। श्वेतमात्रं कथयामः चेत् तर्हि केवलस्य श्वेतभूतस्य गुणस्य अथवा रूपविशेषस्यापि ग्रहणं भवति इति भावः। तदेव अग्रे पश्यन्तु, शुक्लशुक्लं रूपं कोऽर्थः? शुक्लसदृशम् इत्यर्थः। ईषत् इति यावत् पूर्णतया शुक्लं नास्ति, परन्तु शुक्लसदृशं वर्तते। तत्र नाम पटुपट्वी पटुपटुः पटुसदृशः नाम पटुपट्वी पटुपटुः इत्यत्रापि अयमर्थः कुतः आगतः? पटुसदृशः ईषत्पटुः वा इति। अयमर्थः अत एव आगतः। कुतः? यतोहि प्रकृते सिद्धान्तः क्रियते। नाम गुणवचनत्वं नाम किं, कीदृशं? गुणोपसर्जनद्रव्यवाची केवलगुणवाची च एव अत्र गृह्यते, यस्य प्रकृते द्वित्वं कर्मधारयवद्भावश्च भवति। तर्हि शुक्लशुक्लं रूपं कोऽर्थः? शुक्लसदृशम् इत्यर्थः। एवं खलु? ततः ईषच्छुक्लमिति यावत् इत्युक्तमेव। अग्रे कथ्यते एवं शुक्लः पटः इति बोध्यं। शुक्लपटः इति पटः इत्यपि। तर्हि अत्र पश्यन्तु, यद् पूर्वं प्राक्तनपङ्क्तौ यदुक्तं नाम गुणवचनत्वस्य व्याख्यानं यस्यां पङ्क्तौ उक्तं, नाम गुणोपसर्जनद्रव्यवाचकः अथवा द्रव्यवाचिनः अथवा द्रव्यवाची यः वर्तते तस्य नाम तदेव गुणः यत्र उपसर्जनत्वेन नाम तत्र गौणत्वेन तिष्ठति, अपि च केवलगुणवाचकः शब्दः यत्र गुणः प्राधान्येन तिष्ठति। एवं खलु? शुक्लशुक्लं रूपं प्रकृते उपसर्जनत्वेन गुणः वर्तते। शुक्लशुक्लः पटः प्रकृते प्रायः अनुपसर्जनत्वेन गुणः वर्तते इति भेदः अस्ति। अत एव तत्र अर्थे अपि किञ्चित् भेदः भवति। अत एव तत्र शुक्लसदृशः ईषच्छुक्लः वा इति वा उच्यते। तदेव उक्तं शुक्लसदृशम् इत्यर्थः ईषच्छुक्लम् इति यावत्। नैव, शुक्लसदृशः ईषच्छुक्लमिति एकः एव विषयः अस्ति वस्तुतः। एवं किल? एवं शुक्लशुक्लः पटः इति बोध्यम् इति कथयति। नाम शुक्लशुक्लं रूपम् इति एकम् उदाहरणं दत्तं, शुक्लशुक्लः पटः इति च अपरम् उदाहरणं दत्तं। नाम अनयोः द्वयोः अपि उदाहरणयोः तत्र कस्मिन् अर्थे प्रकृते नाम कीदृशः अर्थः प्रकृते उदाहरणाभ्याम् अवगन्तव्यः इति अस्माभिः तत्र अवधानं कर्तव्यं भवति। तत्र तदेव यद्मूले उक्तं, नाम गुणोपसर्जनद्रव्यवाचिनः केवलगुणवाचिनश्च इह गृह्यन्ते, नाम तादृशाः शब्दाः अत्र गृह्यन्ते इति भावः। अपि च तत्र सादृश्यार्थः इति कुतः इति तु प्रकारे गुणवचनस्य इत्यत्र प्रकारे इत्यस्य ग्रहणेन जायते। सूत्रार्थः दृष्टः खलु अस्माभिः, सादृश्ये द्योत्ये गुणवचनस्य द्वे स्तः तच्च कर्मधारयवत् इति भवति इति अयं विशेषः एषु उदाहरणेषु भवति। इदानीं वयम् अग्रे प्रकृते वार्तिकम् अस्ति तत् पठामः। व्याख्याता इङ्गितं करोति आनुपूर्व्य इति।
वार्तिकं वर्तते आनुपूर्व्ये द्वे वाच्ये इति। नाम तत्र वार्तिकस्य पदपरिचयं प्राप्नुमः। आनुपूर्व्ये इति सप्तम्यन्तं पदं भवति, द्वे इति द्वितीयान्तं भवति, प्रथमाविभक्तेः द्विवचनान्तं, प्रथमाविभक्तेः द्विवचनान्तं पदं भवति। वाच्ये इत्यपि प्रथमाविभक्तेः द्विवचनान्तमेव भवति, द्वे इत्यस्य विशेषणम्। कोऽर्थः वार्तिकस्य इति चेत् आनुपूर्व्यार्थे गम्यमाने अथवा आनुपूर्व्ये गम्यमाने, आनुपूर्व्यं नाम तदेव क्रमशः जायमानत्वं, तादृशः अर्थः यदा विवक्षितः भवति तर्हि तद्वाचकस्य शब्दस्य द्वित्वं भवति इति अर्थः। व्याख्याता कथयति अत्र वार्तिके कर्मधारयवत् इति न सम्बध्यते। कर्मधारयवत् इत्यस्य सम्बन्धः अस्मिन् वार्तिके नास्ति। अग्रे कथयति तदुदाहरणे भाष्ये सुब्लोपादर्शनात् इति अभिप्रेत्य उदाहरति। नाम अस्य उदाहरणत्वेन भाष्ये सुब्लोपस्य अदर्शनं दृश्यते। नाम सुब्लोपः तत्र न जातः वर्तते इत्येव तत्र दृश्यते। सुब्लोपादर्शनात्, सुब्लोपस्य अदर्शनात्, अतः प्रकृते तदेव नाम कर्मधारयवद्भावः न भवति। भाष्ये तथा उदाहरणसामर्थ्यात्, अतः तदभिप्रेत्य उदाहरणं प्रस्तौति। मूले मूल इति, मूले मूले स्थूलः इत्युच्यते खलु, नाम उदाहरणमस्ति। कोऽर्थः नाम कथम् अत्र आनुपूर्व्यं गम्यते। यद्यपि इदम् आनुपूर्व्यम् अपि अस्माकं कृते नूतनः विषयः नास्ति, आनुपूर्व्यविषये अपि वयं तत्र पठितवन्तः स्मः, श्रुतवन्तः स्मः पूर्वम्। अव्ययं विभक्तिसमृद्धिवृद्ध्यर्थाभावाच्चया सम्प्रति शब्दप्रादुर्भावपश्चात्यथानुपूर्व्य अनुज्येष्ठमिति उदाहरणं तत्र पठितमासीत् इति भवन्तः स्मरेयुः। अतः आनुपूर्व्यशब्दस्य अपि अस्माकं परिचयः अस्त्येव। कथयति मूले मूल इति, नाम मूले तत्र उदाहरणं दत्तमस्ति, मूले मूले स्थूलः इति। कोऽर्थः कथयति अग्रे पूर्वपूर्वमूलभागः उत्तरोत्तरमूलभागापेक्षया स्थूलः इति यावत्। नाम पूर्वपूर्वमूलभागः यः वर्तते सः मूलभागः उत्तरोत्तरमूलभागापेक्षया स्थूलः भवति। वृक्षेषु अथवा वृक्षाणां मूले तथा दृश्यते खलु। आरम्भे यः मूलभागः भवति सः ईषत् स्थूलः भवति। अग्रे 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 यथा यथा तद् मूलं गच्छति तथा तथा तत् कृशत्वं प्राप्नोति। मूलस्य अन्तिमः भागः अतीव स्थूलः भवेत्, यतः तस्य मूलस्य आरम्भः जातः ततः सः भागः कृशः भवेत् इति न भवति। एवं खलु। अतः तत्र आनुपूर्व्यं किञ्चन वर्तते। सर्वदापि वृक्षाणां मूलानि यानि भवन्ति तानि यतः मूलस्य आरम्भः भवति तत्र स्थौल्यं भवति, ततः अग्रे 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 कृशत्वं दृश्यते। अत एव तत्र उक्तं मूले मूले स्थूलः इति। एवं खलु। एतादृशानि अन्यानि अपि उदाहरणानि भवितुम् अर्हन्ति। एवं खलु। अतः प्रकृते किञ्च प्रकृतिवीप्सार्थोऽपि नास्ति, अतः वार्तिकेन तत्र द्वित्वम् उक्तम्। अत्र आनुपूर्व्यार्थः अपेक्षितः इति कारणात्। अस्तु, अग्रे अत्र पुनः वार्तिकमस्ति। वार्तिकं वर्तते एवं व्याख्याता इङ्गितं करोति। सम्भ्रमेणेति मूले पश्यन्तु,
सम्भ्रमेण प्रवृत्तौ यथेष्टम् अनेकधा प्रयोगः न्यायसिद्धः इति। व्याख्याता कथयति वार्तिकमिदं नाम इदं वार्तिकं भवति। सम्भ्रमेण इति प्रथमं पदं तृतीयान्तं भवति। प्रवृत्तौ इति सप्तम्यन्तं पदं भवति प्रवृत्तिशब्दस्य। यथेष्टम् इति अव्ययीभावम्, इष्टम् अनतिक्रम्य यथेष्टं नाम अव्ययीभावसमासस्थम् इदं पदं भवति। अनेकधा इत्यपि धा प्रत्ययान्तम् अव्ययं भवति, न एकधा अनेकधा। प्रयोगः प्रथमान्तं भवति न्यायसिद्धः, न्यायेन सिद्धः न्यायसिद्धः इति सप्तम्यन्तं च भवति। सम्यक्। अग्रे वार्तिकस्य अर्थः ज्ञातव्यः वर्तते। कथयति व्याख्याता आदौ तत्र सम्भ्रमशब्दः यः प्रयुक्तः, यस्य तृतीयान्तत्वेन श्रवणं दृश्यते, अर्थात् तृतीयान्तत्वेन यत्पदं दृश्यते वार्तिके। कथयति सम्भ्रमो भयादिकृता त्वरा अनुक्षणम् अस्माकं पुरतः, अथवा अकस्मात् अस्माकं पुरतः किञ्चित् भयम् उत्पन्नं भवति। तदा तद्भयकारणात् वयं त्वरां प्रकटयामः, क्वापि धावामः अथवा किमपि तस्य निवारणार्थं, भयनिवारणार्थं कञ्चन यत्नं कुर्मः। अतः तत्र उच्यते सम्भ्रमः भयादिकृता त्वरा। अग्रे कथयति तेन प्रवृत्तौ गम्यमानायां, तादृशसम्भ्रमेण या प्रवृत्तिः अस्माकं वा अथवा यः भयं प्राप्नोति तस्य वा प्रवृत्तिः गम्यमाना भवति अथवा प्रवृत्तिः जायते, तादृशप्रवृत्तौ गम्यमानायां यथेष्टम् इच्छानुसारेण, यथेष्टम् अर्थात् इच्छानुसारेण, इष्टम् अनतिक्रम्य अर्थात् इच्छानुसारेण अनेकधा शब्दः प्रयोक्तव्यः। नाम अनेकधा, असकृत् शब्दः प्रयोक्तव्यः, नाम प्रयोक्तुं शक्यः इति वक्तव्यम् इत्यर्थः। कथयति अनेकधा इत्युक्तेः द्वे इति निवर्तते, नाम पूर्वं सर्वस्य द्वे इति कृतं वर्तते खलु, तस्मात् द्वे इत्यस्य अनुवर्तनं न भवति। तस्य तु निवृत्तिः एव तत्र भवति। एवं खलु। अतः तत्र उदाहरणेषु इतोपि स्पष्टीभविष्यति। नाम वारद्वयमेव अत्र प्रयोक्तव्यः अथवा पदं द्विधा नाम द्वित्वादेशमेव प्राप्नोति इति नास्ति, अनेकादेशमपि प्राप्नुयात् अथवा यथेष्टतया आदेशं प्राप्नुयात्। यथा अग्रे यथेष्टम् इत्युक्तेः असकृत्वे अपि एकस्य प्रयोगः स्यात् इति शङ्कां निरस्यति। नाम यथेष्टम् इति यदि कथयति भवान्, यथेष्टम् इत्युक्तेः असकृत्वे अपि, असकृतं न सकृत् असकृत् अर्थात् अनेकवारम्, असकृत्वेपि एकस्य प्रयोगः स्यात्, नाम एकस्य प्रयोगः असकृत्वे स्यात्। यद्यपि उक्तं किं वर्तते, सर्वस्य द्वे इति उक्तं वर्तते इति एतादृशी शङ्का न कर्तव्या। तथा प्रयोगाः दृश्यन्ते। कुतः? कथं न्यायसिद्धः इति। एवं खलु। नाम न्यायसिद्धः नाम कोऽर्थः? कथयति यावद्वारं प्रयोगे सति बोद्धा अर्थं प्रत्येति तावद्वारमेव प्रयोगः इति। एवं खलु। नाम यावद्वारं प्रयोगे सति, नाम प्रयोगः यावद्वारं तत्र कृतः, बोद्धः अर्थं प्रत्येति, नाम बोद्धः यः वर्तते सः अर्थस्य अर्थम् अवगच्छति अथवा अर्थम् अवगत्य अर्थं प्रति एति, नाम अर्थं पुरस्कृत्य तं शब्दं वक्तुम् इच्छति।
तावद्वारमेव प्रयोगः, तावद्वारं तत्र प्रयोगः भविष्यति, नाम यथेष्टं प्रयोगः भविष्यति इति भावः। कथयति बोधात्मकफलपर्यवसायित्वात् शब्दप्रयोगस्य इत्यर्थः। नाम फलपर्यवसायित्वं भवति प्रकृते। यावत्पर्यन्तं तत्र बोधः न जायेत, बोधात्मकफलपर्यवसानं यावत्पर्यन्तं न जायेत तावत्पर्यन्तं शब्दस्य प्रयोगः तत्र क्रियमाणः एव भवति। एतच्च भाष्ये स्पष्टं, नाम एवं रीत्या भाष्ये स्पष्टीकरणं कृतं वर्तते। कथयति अग्रे, अत्रापि कर्मधारयवत्व अनतिदेशान्न सुबुलुक्, नाम कर्मधारयवत्वं न भवति अत्र, कर्मधारयातिदेशः अत्र न भवति, अतः सुब्लुक् अपि न भवति। कुतः? भाष्ये तथैवोदाहरणात्, भाष्ये तथा उदाहरणानि दृश्यन्ते, अतः। एवं खलु। अतः तत्र उदाहरणं पश्यन्तु मूले। सर्पः सर्पः बुद्ध्यस्व बुद्ध्यस्व इति वारद्वयं तु भवत्येव। यथेष्टम् अनेकधः इति प्रयोगः कृतः, एवं खलु। अपि च ततोपि अधिकं भवितुं सर्पः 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 बुद्ध्यस्व बुद्ध्यस्व बुद्ध्यस्व। तदेव उक्तं खलु, बोधात्मकफलपर्यवसायित्वात् शब्दप्रयोगस्य इत्यर्थः। तदेव ततः पूर्वं प्राक्तनपङ्क्तिं च पश्यन्तु, यावद्वारं प्रयोगे सति बोद्धः अर्थं प्रत्येति। अर्थं प्रतिगच्छति, तावत् वारं तत्र प्रयोगः भवति। यावत् पर्यन्तम् ओहो एषः सर्पः अस्ति इति बोधः तत्र न जायेत, तावत् पर्यन्तं सः वदन्नेव गच्छति, ओहो सर्पः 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 सर्पः। तेन स्वयं तु बोधः कृतः, नाम ओ सर्पः वर्तते, अतः त्वमपि बुद्ध्यस्व, इतः अपसर गच्छ, अन्यत्र गच्छ इति। अतः मध्यमपुरुषस्य प्रयोगः खलु कृतः। सर्पः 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 बुद्धिस्व बुद्धिस्व बुद्धिस्व। यावत्पर्यन्तं सः अपरः तत्र यस्य कृते उच्यमानं वर्तते सः तत्र इदं नावधारयति, नाम सर्पः अस्ति अत्र, इतः अपसरणीयम्, अन्यथा दशनं करिष्यति एषः, तावत्पर्यन्तं तत्र द्वित्वं भविष्यत्येव, अथवा तेषां यथेष्टं शब्दानां प्रयोगः भविष्यत्येव। तदेव मूले वार्तिकस्य अभिप्रायः। पश्यन्तु, सम्भ्रमेण प्रवृत्तौ यथेष्टम् अनेकधः प्रयोगः न्यायसिद्धः इति। न्यायसिद्धो नाम लौकिकव्यवहारेण एतादृशः प्रयोगः सिद्धः वर्तते। अत्र 5 वारं वा 6 वारं वा 7 वारं वा इति एतादृशः नियमः नास्ति, लोके तथा व्यवह्रियते वा न वा। एतादृशः प्रयोगः अन्यत्रापि शक्यन्ते, सम्भ्रमेण यत्र प्रवृत्तिः जाता वर्तते तत्र। समीचीनम्। तर्हि तदेव एकः यदा अपरम् अपि सावधानम् अत्र कुर्वन्नस्ति तदा एतादृशं वाक्यं प्रवर्तते। तत्र च नाम या कापि सीमा नास्ति, नाम वारद्वयमेव प्रयोक्तव्यं न, यावत्पर्यन्तं बोध्यमानस्य अपरस्य बोधः न जायेत आं सर्पः वर्तते तावत्पर्यन्तं तत्र वदतैव गन्तव्यम्, अथवा गम्यते, लोके तथा दृश्यते, अतः तदपि वार्तिककारेण प्रकृते तस्यापि नियमनम् अत्र कृतम्। समीचीनम्। इति एतावान् विशेषः अस्मिन् वार्तिके भवति। अग्रिमम् अपि प्रकृते वार्तिकमेकं वर्तते, तत् पश्यामः।
वार्तिकं वर्तते क्रियासमभिहारे च इति। वार्तिके द्वे पदे स्तः क्रियासमभिहारे च इति अव्ययपदं भवति। क्रियायाः समभिहारः, क्रियासमभिहारः। कथयति वार्तिकमिदं व्याख्याता कथयति, नाम इदं वार्तिकं वर्तते। सामान्येन वार्तिकस्य अर्थः भवति क्रियासमभिहारे गम्यमाने अपि क्रियापदस्य द्वित्वं भवति। क्रियापदस्यापि द्वित्वं भवति इति तु व्याख्यानेन अग्रे अस्माभिः ज्ञास्यते। समविहारः इत्यस्यापि अर्थविषये अग्रे चर्चा करिष्यते। कथयति द्वे स्तः इति शेषः, नाम क्रियासमविहारे अर्थे गम्यमाने अपि शब्दस्वरूपस्य द्वे भवतः। कथयति पौनः पुण्यं भृशत्वं च क्रियासमभिहारः। एवं खलु धातोरेकाचो हलादेः क्रियासंविहारे यङ् प्रत्ययेषु यङ् लुवन्तेषु चापि अयमर्थः अस्माभिः अग्रे पठिष्यते। तत्र तदेव यङन्तानाम् अर्थः कः? पौनः पुण्यत्वम् अथवा भृशत्वम् इति क्रियासमविहारशब्दस्य अर्थः उक्तः। अग्रे कथयति लोडन्तविषयम् एव इदम्। लोडन्तसन्दर्भे एव, नाम लोट् लकारः यस्य अन्ते भवति तादृशसन्दर्भे एव इदं प्रयुज्यते। अर्थात् क्रियापदानाम् अयं विशेषः भवति। लोट् लकारः क्रियापदेषु प्रयुज्यते। एवं खलु अग्रे कथयति क्रियासमविहारे लोट् लोटो हि स्वौवाच तद्ध्वमोः इति सूत्रभाष्ये क्रियासमविहारे लोण् मध्यमपुरुषैकवचनस्य, अर्थात् लोटः मध्यमपुरुषस्य एकवचनस्य द्वे भवतः इति वक्तव्यमिति पाठम् अभिप्रेत्य उदाहरति। एकं सूत्रमेव वर्तते, किं? क्रियासमविहारे लोट् लोटो हि स्वौवाच तद्ध्वमोः इति। तस्मिन् सूत्रभाष्ये तदेव क्रियासमविहारार्थे लोटः मध्यमपुरुषैकवचनस्य द्वे भवतः इति वक्तव्यम्। एवं रीत्या वचनम् अस्ति तत्र। अतः तत्रत्यं पाठम् अभिप्रेत्य, अथवा नाम अस्मिन् सन्दर्भे, नाम एतादृशक्रियासमविहारे गम्यमाने द्वित्वं भाष्ये दृश्यते। अतः तत्र यथा उदाहरणं दत्तं वर्तते तादृश उदाहरणं पुरस्कृत्य प्रकृते अपि उदाहरति इति भावः। किं? लुनीः इत्येव अयं लुनाति इति। लुनीः इत्येव अयं लुनाति। तत्र लवनं कुरु, कर्तनं कुरु इत्येवं कुर्वन्, अर्थात् इत्येवं वदन् एषः लुनाति, नाम कर्तनं करोति अथवा लवनं करोति इति। एवं खलु कथयति लुञ्छेदने अस्मात्, अयं धातुः तत्र वर्तते। क्रियासमविहारे लोट् लोटौ हि स्वौवाच तद्ध्वमोः इति लोट्, नाम प्रकृत उदाहरणं यदिदम् उदाहरणं वर्तते, किं? लुनीः इत्येवं लुनाति, नाम लुनीः इति लोट्, नाम लूञ्छेदने इति क्रयादिगणे पठितस्य धातोः लोट् लकारे प्रथमपुरुषस्य मध्यमपुरुषस्य एकवचनस्य क्रियापदं भवति। तत्र लोट् विधानं केन? तद् यद्यपि अस्माभिः लकारार्थप्रकरणे पठिष्यते, परन्तु सद्यः उदाहरणचर्चा आरब्धा वर्तते इति कृत्वा उच्यमानं वर्तते। कथयति लुञ्छेदने अस्मात् क्रियासमविहारे लोट् लोटो हि स्वौवाच तद्ध्वमोः इति लोट् लकारः भवति। अतः लुनीः इति दृश्यते। कथयति तस्य हि इत्यादेशः स्नाविकरणं, तस्य हि इत्यादेशः, लोट् आयाति खलु, लोटः सिप्
इति आदेशः भवति, सिपः हि इति आदेशः भवति, एवं किल, सेह्रेपिच्च इत्यादिकं। हिस्वौ वस्तुतः एतेनैव हि इत्यपि भवति, लोट् लोटो हिस्वौ वाचतत्वमो एतेनैव हि अपि भवति। हि इत्यादेशः श्नाविकरणः, श्ना इति विकरणप्रत्ययः अपि तत्र भवति इति भावः। लुनीः इत्यस्य क्रियापदस्य विषये इदम् उक्तम्, एवं खलु कथयति। लुनीः इत्यस्य अनेन द्विर्वचनं, नाम इदं यद् वार्तिकम् अस्माभिः अत्र पठ्यमानं वर्तते, एतेन वार्तिकेन हि इत्यस्य द्विर्वचनं नैव, लुनीः इति समग्रस्य तिङन्तस्य अथवा क्रियापदस्य द्विर्वचनं भवति। ततः अग्रे कथयति, यथा विध्यनुप्रयोगः पूर्वस्मिन् इति। एवं किल, एतदपि सूत्रं वर्तते। किमुच्यते? पूर्वस्मिन् लोटविधाने यथा विध्यनुप्रयोगः भवति, नाम यस्मात् धातोः लोड् विहितः स एव धातुः अनुप्रयोक्तव्यः, नाम तस्य एव धातोः अनुप्रयोगः तस्मिन् वार्तिके कर्तव्यः इति यथा विध्यनुप्रयोगः पूर्वस्मिन् इत्यनेन उच्यते। तच्च अस्माभिः अग्रे पठिष्यते। समीचीनं। यथा विध्यनुप्रयोगः पूर्वस्मिन् इति अनुप्रयोगः। अग्रे कथयति, तस्माल्लडादयः, अतः प्रकृते लडादयो भवन्ति, अतः लुनाति इति अपि श्रूयते, नाम यस्य अनुप्रयोगः भवति। लुनीः लुनीः इत्येवम् इत्येवायन् लुनाति, तत्र लुनाति इत्यस्य अनुप्रयोगः वर्तते। तत्रापि विधानम् अस्ति, यथा विध्यनुप्रयोगः पूर्वस्मिन्, तत्सर्वम् अग्रे पठिष्यते। यद्यपि प्रकृते तु क्रियासमविहारे द्वित्वं तावदेव विशेषः अस्ति, तावानेव विशेषः अस्ति, एवं खलु। कथयति अग्रे, अतिशयेन पुनर्वालवनं लुनीः इत्यस्य द्विरुक्तस्य अर्थः। अतिशयेन, यतोहि क्रियासमविहारः इत्यस्य कोऽर्थः उक्तः? पौनःपुण्यम् अथवा भृशत्वम्। अतिशयेन अर्थात् भृशत्वं, पुनर्वा अर्थात् पुनः पुनः। पुनर्वालवनं लुनीः इति द्विरुक्तस्य अर्थः, नाम वारद्वयं लुनीः इति यदुक्तं तस्य द्विः उक्तस्य अयम् अर्थो भवति इति भावः। कथयति, एककर्तृकं लवनम् अनुप्रयोगस्य अर्थः। अनुप्रयोगे यत् क्रियापदं दृश्यते लुनाति, तस्य तु एककर्तृकं लवनं, नाम अनुप्रयोगद्वारा या क्रिया तत्र बुध्यमाना वर्तते, तत्र तस्याः क्रियायाः तु एकः एव कर्ता, परन्तु सः लुनीः लुनीः इति, नाम तेन सह यः वर्तते कश्चन अन्यः जनः कर्तनं कुर्वन्, कर्तनं कर्तुं, सस्यादीनां कर्तनं कर्तुं यः आहूतः वर्तते, तस्य कृते इत्थम् एतेन कर्तनं कुर्वन् यः वर्तते तेन उच्यमानं वर्तते। तत्सन्दर्भे इदं वार्तिकं, तत्र लोट्लकारः केन सूत्रेण इत्यादिकं सर्वं व्याख्यात्रा अत्र उक्तं। यद्यपि मूले तु क्रियासमविहारे इत्यनेन द्वित्वं भवति, परन्तु अत्र जिज्ञासाः भवन्ति यदि, नाम क्रियापदमेव अत्र उदाहरणत्वेन किमर्थं स्वीकृतं वर्तते, तादृशजिज्ञासायाः उपशमनार्थम् एतावत् विवरणं वक्तुं गतवान् अस्माकं व्याख्याता, अथवा एतावन्तं विवरणं एतावद्विवरणं वक्तुम् अत्र अपेक्षाम् अनुभूतवान् व्याख्याता, अतः उक्तवान्। एवं खलु। अग्रे कथयति, अग्रे अत्र अस्ति, अग्रिमपङ्क्तौ पङ्क्तिद्वयेन कश्चन विशेषः अस्ति, काचित् सूचना अत्र व्याख्यात्रा प्रदास्यते। तत्सर्वं वयम् अग्रिमे पाठे पठिष्यामः। अद्यतनपाठः तावत् अस्माभिः अत्रैव उपसंह्रियते। अत्रैव मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च वैयाकरणसिद्धान्तकौमुद्याः द्विरुक्तप्रकरणस्य अस्य अस्माकं क्रमे एषः चतुर्थः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।